श्रीरामाष्टकम्। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव राममद्वयम्। जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजे हि राममद्वयम्। निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजे हि राममद्वयम्। सप्रपञ्चकल्पितं ह्यनामरूपवास्तवं निराकृतिं निरामयं भजे हि राममद्वयम्। निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजे हि राममद्वयम्। भवाब्धिपोतरूपकं ह्यशेषदेहकल्पितं गुणाकरं कृपाकरं भजे हि राममद्वयम्। महासुवाक्यबोधकैर्विराजमानवाक्पदैः परं ब्रह्मव्यापकं भजे हि राममद्वयम्। शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदैशिकं भजे हि राममद्वयम्। रामाष्टकं पठति यः सुकरं सुपुण्यं व्यासेन भाषितमिदं शृणुते मनुष्यः। विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् इति श्रीव्यासमुनीन्द्ररचित श्रीरामाष्टकं सम्पूर्णम्।